अभिवादे अहमस्मि गवीषद् द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। राष्ट्रीय जनतांत्रिक संयुतेः प्रत्याशी सीपी राधाकृष्णन् इत्येषः अद्य प्रातः 11 वादने उपराष्ट्रपतिपदस्य निर्वाचनार्थं नामाङ्कनं कुर्यात्। प्रधानमन्त्री नरेन्द्र मोदी सीपी राधाकृष्णन् इत्येतस्य नामाङ्कनस्य प्रस्तावकत्वेन भविष्यति। तत्रैव उपराष्ट्रपतिपदस्य निर्वाचनक्रमे इंडी इत्येतस्याः संयुतेः प्रत्याशी बी सुदर्शन रेड्डी इत्येषः श्वः स्वीयं नामाङ्कनपत्रं प्रपूरयिष्यति इति। संसदः प्रावृट् सत्रस्य अन्तिमे चरणे अद्य लोकसभायाम् उपस्थापयितुं 4 नूतनानि विधेयकानि सूचीबद्धानि सन्ति। एतेषु जम्मूकश्मीर पुनःसंघटनविधेयकं, संविधानस्य 63अधिकैकशततमं संशोधनविधेयकम् अथ यूटी इत्याख्यं संशोधनविधेयकं च गृहमन्त्री अमितशाहः उपस्थापयेत्। तत्रैव चतुर्थम् ऑनलाइन गेमिंग बिल इत्याख्यं विधेयकं केन्द्रीयमन्त्री अश्विनी वैष्णवः लोकसभायां प्रस्तुतं कुर्यात्। तत्रैव राज्यसभायाम् अद्य ऐषमः भारतीय प्रबंध संस्थान संशोधन विधेयकं सूचीबद्धमस्ति। केन्द्रीय शिक्षामंत्री धर्मेन्द्र प्रधानः एतत् विधेयकं विचारार्थम् अभ्युपगमनार्थं च उपस्थापयेत्। ध्येयं यत् एतत् भारतीय प्रबंध संस्थान संशोधन विधेयकं लोकसभया प्रागेव पारितं गतम् अस्ति। तत्रैव लोकसभायां गतदिने ऐषमः भारतीय प्रबंधन संस्थान संशोधन विधेयकं पारितम् अभवत्। एतेन विधेयकेन गुवाहाटीनगरे भारतीय प्रबंधन संस्थानस्य स्थापनायाः मार्गः प्रशस्तः जातः। भारतीय विदेश सेवायाः गतवर्षीय समूहस्य 33 प्रशिक्षुधिकारिणः गतदिने प्रधानमन्त्रिणं नरेन्द्र मोदिनं तदीयावासे मिलितवन्तः। एतस्मिन् अवसरे प्रधानमन्त्री भारतस्य विश्वबन्धुत्वेन भूमिकां प्रकाशितवान्। प्रशिक्षुभिः समं संवादं साधयन् प्रधानमन्त्री भविष्यकालिकं राजनयसम्बद्धं महत्त्वं तत्र रेखाङ्कितवान्। असौ उक्तवान् यत् 47-अधिक-2000 यावत् विकसितभारतस्य लक्ष्यं प्राप्तुं विदेशसेवाधिकारिणां महत्त्वपूर्णा भूमिका भविष्यति इति। प्रधानमन्त्रिणः नरेन्द्र मोदिनः अध्यक्षतायां समाचरिते उपवेशने गतदिने केन्द्रीयमन्त्रिमण्डलेन अनेके महत्त्वपूर्णाः निर्णयाः स्वीकृताः। केन्द्रीयमन्त्री अश्विनी वैष्णवः तावत् केन्द्रीयमन्त्रिमण्डलस्य निर्णयानां विषये तत्र सूचितवान्। असौ विज्ञापितवान् यत् केन्द्रीयमन्त्रिमण्डलेन राजस्थानराज्यस्य कोटाबून्दीस्थले विमानपत्तनस्थलस्य निर्माणार्थम् अभिस्वीकृतिः प्रदत्ता इति। तत्रैव केन्द्रीयमन्त्रिमण्डलेन कटक भुवनेश्वर मध्ये 6 लेन एक्सप्रेस कंट्रोल इत्येतस्मै विशिष्टमार्गसंरचनार्थमपि स्वीकृतिः प्रदत्ता। एताः परियोजनाः 7,300 रूप्यकैः निर्मिताः भविष्यन्ति। भारत चीन सीमा प्रकरणे राष्ट्रीय सुरक्षा परामर्शदः अजीत डोभालः अथ चीन देशस्य विदेशमन्त्री वांग यी इत्येषः नवदिल्ल्यां 24तम विशेषप्रतिनिधिस्तरीयां वार्तां समाचरितवन्तौ। पक्षद्वयेन अपि सीमावार्तायाः प्रारम्भिकपरिणामेषु विचारादानप्रदानं समाचरितम्। अथ सीमाक्षेत्रे शान्तिस्थिरतां सुनिश्चेतुं संयुक्तरूपेण प्रबन्धनं करिष्यते इत्यपि विज्ञापितम्। विदेशमंत्री डॉक्टर एस जयशंकरः त्रिदिनात्मिकीम् आधिकारिकयात्रामुद्दिश्य रशियादेशं गतः अस्ति। डॉक्टर एस जयशंकरः अद्य रशियादेशे आयोज्यमानस्य भारत-रशियादेशयोः अन्तःप्राशासनिकायोगस्य 26तमस्य उपवेशनस्य साहाय्याध्यक्षतां कुर्यात्। एतत् उपवेशनं व्यापारार्थिक विज्ञान प्रविधि सांस्कृतिक सहयोगेषु च केन्द्रितं स्यात्। रशियादेशस्य यात्रावधौ विदेशमन्त्री मॉस्को नगरे आयोजयिष्यमाणं भारत-रशिया व्यापारमञ्चमपि सम्बोधयिष्यति। तत्रैव डॉक्टर एस जयशंकरः रशियादेशस्य स्वीयं समकक्षं सम्मिल्य द्विपक्षीयविषयाणां समीक्षामपि करिष्यति।
देशस्य अनेकेषु राज्येषु संस्कृतसप्ताहप्रसङ्गे विविधकार्यक्रमाः अभवन्। एतस्मिन् क्रमे गुजरातराज्ये विशेषकार्यक्रमाः समायोजिताः। तावत् कतिपयदिनेभ्यः पूर्वं गान्धीनगरस्थिते टाउन् हाल् इत्यत्र आयोजिते प्रथमे राज्यस्तरीये संस्कृतकार्यक्रमे गुजरातराज्यस्य राज्यपालः अध्यक्षतां कृतवान्। एतस्मिन् अवसरे गुजरातराज्यस्य शिक्षामन्त्री, शिक्षाराज्यमन्त्री, शिक्षाविभागीयः प्रधानसचिवः च उपस्थिताः आसन्। एतस्य संस्कृतसप्ताहसमारोपसत्रस्य समायोजनं गुजरातराज्यसंस्कृतबोर्ड् इत्यनेन कृतमासीत्। गुजरातराज्यसंस्कृतबोर्ड् इत्यस्य अध्यक्षः हिमाञ्जय पालीवालः संस्कृतस्य महत्तां तत्र प्रतिपादितवान्। अस्माकं भारतस्य आत्मा संस्कृतमस्ति। दर्शनस्य, सांस्कृतिकपरम्परायाः, ज्ञानस्य आधारः संस्कृतमस्ति। संस्कृतं नास्ति तर्हि भारतं नास्ति। अतः संस्कृतेन विना भारतस्य कल्पनां कर्तुं न शक्यते। भारते संस्कृतम् अस्ति चेदेव भारतमस्ति इति विचिन्त्य देशे सर्वत्र संस्कृतभाषायाः संरक्षणाय, संवर्धनाय, प्रचार प्रसाराय च विभिन्नाः संस्थाः कार्यं कुर्वन्ति। भारतस्य विभिन्नेषु राज्येषु संस्कृत बोर्ड्स् अथवा संस्कृत अकादमी अथवा संस्कृत मन्त्रालयाः सन्ति। कार्यक्रमस्य अध्यक्षपदं निर्वहन् राज्यपालवर्यः आचार्य देवव्रतः संस्कृतस्य प्रचारप्रसारार्थं प्रधानमन्त्रिणः नरेन्द्र मोदिनः नेतृत्वं प्रशस्तवान्। मैं भारत के यशस्वी प्रधानमंत्री श्रीमान नरेंद्र मोदी जी को समस्त भारत के संस्कृत प्रेमियों की ओर से बहुत उनका धन्यवाद भी करता हूं, बधाई भी देता हूं कि उन्होंने संस्कृत के महत्व को समझते हुए इस भाषा को कितना अनिवार्य रूप से सब लोगों तक पहुंचना चाहिए, इस दिशा में राष्ट्रव्यापी बहुत बड़ा कार्य किया। हमारी नई शिक्षा नीति और पूरे देश में इस बार संस्कृत सप्ताह कार्यक्रमों का आयोजन और 12वीं क्लास तक संस्कृत को एक अनिवार्य विषय बनाया जा रहा है। ये हम सब के लिए परम सौभाग्य की बात है। संस्कृत कार्यक्रमे भाषमाणः आचार्य देवव्रतः भारतीय ज्ञानपरम्परायां वेदानां भारतीय संस्कृतेः च भूमिकां प्रतिपादितवान्। हमारी ज्ञान परंपरा का आधार वेद हैं। ऋग्वेद, यजुर्वेद, सामवेद और अथर्ववेद। और ये चारों वेद जो हैं, ध्यान करो इस बात को, इनको भारतीय ऋषियों ने ईश्वरीय ज्ञान माना है। ये मनुष्य के द्वारा लिखित नहीं है। इसलिए भारत के ऋषियों ने कहा कि उसका लेखक कोई नहीं, वो परमात्मा की कृपा से अग्नि, वायु, आदित्य और अंगिरा, ये 4 ऋषि थे जब सृष्टि की उत्पत्ति हुई। भाइयों और बहनों, ये जब दुनिया बनी, ये पहाड़ बने, ये नदियां बनी, ये समुद्र बने, ये जो प्रकृति ये बनी, जीव जंतु पक्षी, और जब मनुष्य अवतरण हुआ तो उन मनुष्यों में भी सर्वाधिक श्रेष्ठ पवित्र आत्मा जो सीधे मोक्ष के बाद मानव के रूप में आए थे, उस काल को भोग करके, वो 4 ऋषि थे। वो सर्वाधिक पवित्र आत्मा थे। हमारा समस्त ज्ञान का भंडार ही संस्कृत में। हमारे वेद, दर्शन, रामायण, महाभारत, गृह्य सूत्र, स्रोत सूत्र, ब्राह्मण ग्रंथ, जितना भी साहित्य है वो सारा का सारा संस्कृत भाषा में, ऋषियों की भाषा में। तो उसको जानेंगे तभी तो भारत को जान पाएंगे हम क्या थे। वो भाषा। पुणे नगरे संस्कृतदिवसमालक्ष्य 50 सुप्रतिष्ठिताः संस्कृतसंस्थाः संयुक्तसंस्कृतदिनकार्यक्रमम् आयोजितवत्यः।
फर्ग्यूसन् महाविद्यालये एषः कार्यक्रमः सम्पन्नः। कार्यक्रमे भण्डारकर प्राच्यविद्यासंशोधनसंस्थानस्य प्रबन्धकः, फर्ग्यूसन् महाविद्यालयस्य प्राचार्यः, डेक्कन् कालेज् अभिमतविद्यापीठस्य प्रभारी कुलगुरुः च अतिथिरूपेण सम्मिलिताः जाताः। फर्ग्यूसन् महाविद्यालयस्य विद्यार्थिभिः सांस्कृतिककार्यक्रमाः अपि तत्र प्रस्तुतीकृताः। संस्कृतभारती MIT इत्येताभ्यां संस्थाभ्याम् अभ्यासपूर्णा संस्कृतप्रदर्शनी तत्र स्थापिता आसीत्। तत्रैव मुख्यातिथिना संस्कृतभारत्याः ज्येष्ठकार्यकर्त्रा शिरीष भेडसगावकरवर्येण उक्तं यत् संस्कृतभाषा वैभवसम्पन्ना भाषा। भारतीयं ज्ञानविज्ञानं साहित्यं च मुख्यतः संस्कृते निबद्धमस्ति। एषा संस्कृतभाषा समाजे पुनः सुप्रतिष्ठिता भवेत्, एतदर्थं सर्वेषां सम्भूय प्रयत्नाः अपेक्षिताः सन्ति इति। महाराष्ट्रराज्ये अनारतं जायमानेन वृष्टिकारणेन जनजीवनम् अस्तव्यस्तं सञ्जातं। तत्र जीवनरेखातः रेलयानतः विमानानि यावत् सर्वत्रैव अत्यधिकवृष्टेः दुष्प्रभावः दृष्टिङ्गतः। अत्रान्तरे विद्यालयाः, महाविद्यालयाः अथ प्राशासनिककार्यालयाः पिनद्धाः सूच्यन्ते। BCCI इत्यनया संस्थया ICC महिला क्रिकेट विश्वचषकार्थं भारतीयमहिलादलस्य घोषणा कृता। भारतस्य विशिष्टा महिलाक्रीडिका हरमनप्रीत कौरः दलनायिकात्वेन उद्घुष्टा अस्ति। तत्रैव स्मृति मन्धाना इत्येषा दलस्य सहनायिका भविष्यति। एशियन शूटिंग चैंपियनशिप इत्येतस्यां प्रतियोगितायां भारतीयलक्ष्यवेधकानां भव्यं प्रदर्शनं दृष्टिङ्गतम्। एतस्यां प्रतियोगितायां भारतीयलक्ष्यवेधिका रश्मिका सहगलः स्वर्णपदकद्वयं जितवती। तत्रैव लक्ष्यवेधप्रतियोगितायाम् एतस्यां मनुभाकरः कांस्यपदकं विजितवती। अधुना च प्रमुखवार्ताः। राष्ट्रीय जनतांत्रिक संयुतेः प्रत्याशी CP राधाकृष्णन् इत्येषः अद्य उपराष्ट्रपतिपदस्य निर्वाचनार्थं कुर्यात् स्वीयं नामाङ्कनं। तत्रैव इंडी इत्येतस्याः संयुतेः प्रत्याशी B सुदर्शन रेड्डी इत्यसौ श्वः प्रपूरयिष्यति स्वीयं नामाङ्कनपत्रम्। अध्यन्तर्जालीयद्यूतक्रीडाः विरुध्य प्रतिबन्धादेशपरा सज्जता। लोकसभायाम् अद्य उपस्थापितं स्यात् ऑनलाइन गेमिंग बिल इत्येतत् विधेयकं। तावत् जम्मूकाश्मीर पुनः संघटन विधेयकं समेत्य सदने महत्वपूर्णानि विधायिकार्याणि सन्ति सूचीबद्धानि। त्रिदिवसीय यात्राम् उद्दिश्य रशिया देशं गतः विदेशमन्त्री डॉ एस जयशंकरः स्वीयं समकक्षं मेलिष्यति अथ व्यापारिकोपवेशनेषु अपि कुर्यात् सहभागिताम् असौ। रशिया यूक्रेन संघर्षावसानार्थं प्रयासः तीव्रः जायमानः। बुडापेस्ट इत्यत्र संभाव्यते ट्रम्प जेलेंस्की पुतिन इत्येतेषु त्रिपक्षीया वार्ता। अपि च क्रीडावार्तायाम् एशियन शूटिंग चैंपियनशिप इत्येतस्यां प्रतियोगितायां भारतीयलक्ष्यवेधिकानां भव्यं प्रदर्शनं। रश्मिका सहगलः स्वर्णपदकद्वयं जितवती। तत्रैव मनुभाकरः प्रतियोगितायां कांस्यपदकं विजितवती। एतत् हि वार्तासंस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्। जिंदगी एक गणित है।